वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। मंगलो भगवान विष्णुः मंगलो मधुसूदनः मंगलो पुण्डरीकाख्यो मंगलो गरुडध्वजः माधवो माधवो विष्णुः माधवो माधवो हरिः स्मरन्ति साधवो नित्यं सर्वकार्येषु माधवम्। श्रीमत्पङ्कजविष्ठरो हरिहरो वायुर्महेन्द्रनळः चन्द्रो भास्करवित्तपालवरुणाधर्माधिपलाग्रहः प्रद्युम्नो नळः कुबेरः सुरगणश्चिन्तामणिः कौस्तुभः स्वामी शक्तिधरस्तु लङ्गलधरः कुर्वन्तु ते मङ्गलम्। धेनुर्वश्चा प्रयुक्ता वृषगजतुरगा दक्षिणावर्तवह्निः दिव्यस्त्रीपूर्णकुम्भः द्विजनुपगणिकः पुष्पमाला पताका सद्यं मांसं घृतं वा दधि मधुरजतं काञ्चनं शुक्लधान्यं मुक्ता माणिक्यः लाजः सुकपिकनकुलः कुर्वन्तु ते मङ्गलम्। गङ्गा सिन्धु सरस्वती च यमुना गोदावरी नर्मदा कावेरी सरजू महेन्द्र तनया चर्मन्वती रेणुका क्षिप्रा भगवती महासुरनदी चित्रोत्पला गण्डुकी पुण्यजलाः समुद्रसहिताः कुर्वन्तु ते मङ्गलम्। सावित्री सत्यभामा हिमगिरी तनयारुन्धती जम्बोवत्याः लोपामुद्रा सुभद्रा रतिधृति कमला रेवती रुक्मिणी च रम्भा मेना जसोदा सुरपुरवनिता जानकी वाणपुत्री सर्वा सौभाग्यवत्याः सकलगुणयुक्ताः कुर्वन्तु ते मङ्गलम्। झिल्ली झर्झरिका मृदङ्गपट्टहो भेरी च शङ्खध्वनिः वीणाश्चम्बरुरानकश्च पणवो घण्टारवो घर्गरः ताळकाहळदुन्दुभिः च डम्बरुर्ढका वंशीध्वनिः एते वाद्यगणः सुघोषसहितः कुर्वन्तु ते मङ्गलम्। श्रीचण्डी सिद्धिरूपा शिव शिव गृहिणी शङ्करी सर्वमाता दुर्गा श्यामा सुभद्रा सुरगुरुवनिता जोगिनी जोगमाया गौरी श्रीरामकान्ता गुरपतिवनिता वैष्णवी देवमाता सर्वा देव्यः प्रसन्नाः सकलभयहरा कुर्वन्तु ते मङ्गलम्। श्रीराम पुरुषोत्तमो नरहरि नारायणो रक्षकः श्रीनाथ करुणानिधि क्षतिपति जोगेश्वरी माधवः कंसरीर्धनुजान्तको हरिजगत्प्राणाधिपो केशवः गोपीनाथ गजेन्द्र मोक्षणकरो कुर्वन्तु ते मङ्गलम्।